శ్రీమన్నారాయణీయము 7వ దశకము హిరణ్యగర్భోత్పత్తి. ఏవం దేవ చతుర్దశాత్మక జగద్రూపేణ జాతః పునః తస్యోర్ధ్వం ఖలు సత్యలోకనిలయే జాతోసి ధాతా స్వయం. యం శంసంతి హిరణ్యగర్భమఖిల త్రైలోక్యజీవాత్మకం यो भूद्भीतरजो विकारविकसन्नानासिसृक्षा रसः. सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं कल्वनावाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान्. तावत्त्वं जगतां पते तपतपेत्यावं हि वैहायसीम्. तावत्त्वं जगतां पते तपतपेत्येवं हि वैहायसीं. वाणीमेनमशिश्रवश्रुतिसुखां कुर्वंस्तपः प्रेरणां. कोऽसौ मामवदत्पुमानिति जलापूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता. दिव्यं वर्षसहस्रमात्ततपसा तेन त्वमाराधितः. तस्यैतर्षितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतं. माया यत्र कदापि नो विकुरुते भाते जगद्भो बहिः. शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गताः. सान्द्रानन्दझरी च यत्र परमज्योतिप्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो. यस्मिन्नाम चतुर्भुजा हरिमणि श्यामावदातत्विषो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः. भक्तिप्राप्त तथाविधोन्नतपदा दीव्यन्ति दिव्या जनाः. तत्ते धाम निरस्तसर्वशमलं वैकुण्ठरूपं जयेत्. नानादिव्यवधूजनैरभिवृता विद्युल्लतातुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतीता शान्तरा. विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा. त्वत्पादाम्बुजसौरभैककुतुका लक्ष्मीः स्वयं लक्ष्यते. यस्मिन् विस्मयनीयदिव्यविभवं तत्ते पदं देहि मे. तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्या कल्पदी प्राकृती. श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणं कारणं विस्येषां तव रूपमैक्षत विधिः तत्ते विभो भातु मे. कालाम्भोदकलाय कोमलरुचा चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननं. राजकम्बुगदारिपङ्कजधर श्रीमद्भुजामण्डलं स्रष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत्. दृष्ट्वा सम्भृतसम्भ्रमः कमलभूः त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन्. जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय. द्वैताद्वैतभवत्स्वरूपपरमित्याचष्टतं त्वां भजे. आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्
बन्धोऽपि सञ्जायते इत्याभाषगिरिं प्रतोष्ठनितरां तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन् उल्लासयुल्लाघताम् हिरण्यगर्भोत्पत्ति अनु 7వ दशकं समाप्तं। द्वितीयस्कन्धपरिच्छेदं समाप्तं। हरे श्रीनिवास।